नमस्ते प्रिय प्रेक्षकाः। अत्र मेल्पत्तूर् नारायण भट्टपादेन विरचितात् श्रीमन्नारायणीयात् ब्रह्मणः तपः वैकुण्ठदर्शनं च इति सप्तमतम अध्यायात् समुद्धृतः चतुर्थः श्लोकः अहमत्र पठामि। माया यत्र कदापि नो विगुरुदे भादे जगद्भ्यो बहिः शोकक्रोधविमोहसाध्वसमुखाः भावास्तु दूरं गदाः सान्द्रानन्दझरी च यत्र परमज्योतिः प्रकाशात्मके तत्ते धाम विभावितं विजयते वैकुण्ठरूपं विभो। अथ श्लोकस्य अस्य पदच्छेदः माया यत्र कदा अपि न विगुरुदे भादे जगद्भ्यो बहिः शोकक्रोधविमोहसाध्वसमुखाः भावाः तु दूरं गदाः सान्द्रानन्दझरी च यत्र परमज्योतिप्रकाशात्मके तत्ते धाम विभावितं विजयते वैकुण्ठरूपं विभो। अनन्तरं श्लोकस्य अस्य अन्वयः हे विभो जगद्भ्यः बहिः भादे यत्र माया कदापि न विगुरुदे शोकक्रोधविमोहसाध्वसमुखाः भावाः तु दूरं गदाः परमज्योतिप्रकाशात्मके यत्र सान्द्रानन्दझरी च विभावितं तद् वैकुण्ठरूपं ते धाम विजयते। अथ श्लोकस्य सारांशः भो सर्वव्यापिन् भगवन् सर्वास्वपि जगत्सु बहिर्भागे सुशोभं वर्तमाने अस्मिन् वैकुण्ठलोके मायाशक्तिः कदापि न बाधते। शोकक्रोधमौढ्यभयादि विकारभेदाः तस्मात् दूरे एव वर्तन्ते। अहङ्कारादिमायाकार्याणि शोकक्रोधादिमनोविकाराश्च अदृश्यमानः लोकः भवति वैकुण्ठं महातेजप्रकाशरूपेऽस्मिन् देशे परमानन्दप्रवाहश्च अस्ति। इत्थं प्रकाशयन्तं वैकुण्ठरूपात्मकं च भवतः निवासस्थानं सर्वश्रेष्ठतमं भवतीति श्लोकस्य अस्य आशयः। धन्यवादः।